शुक्रकवचम् अस्य श्री शुक्रकवच स्तोत्रमन्त्रस्य भारद्वाज ऋषिः अनुष्टुप् शुक्रो देवता शुक्रप्रीत्यर्थं जपे विनियोगः मृणालकुन्धेन्दुपयोजसुप्रभं पीताम्बरं प्रसितमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे मे चन्दनद्युतिः पातु मे नासिकाङ्काभ्यो वदनं दैत्यवन्धितः वदनं चोषणः पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु कुक्षिं पातु मनोभ्रजः नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः जानुं जाढ्यहरः पातु जङ्घे ज्ञानवताम्भरः गुल्फौ गुणनिधिः पातु पातु पादौ भराम्भरः स्वर्णान्यङ्घानि मे पातु स्वर्णमाला परिष्कृतः य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः इति श्रीब्रह्माण्डपुराणे शुक्रकवचम्। शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे मे चन्दनद्युतिः पातु मे नासिकाङ्काभ्यो वदनं दैत्यवन्धितः वदनं चोषणः पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु कुक्षिं पातु मनोभ्रजः नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः जानुं जाढ्यहरः पातु जङ्घे ज्ञानवताम्भरः गुल्फौ गुणनिधिः पातु पातु पादौ भराम्भरः स्वर्णान्यङ्घानि मे पातु स्वर्णमाला परिष्कृतः य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः इति श्रीब्रह्माण्डपुराणे शुक्रकवचम्। शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे मे चन्दनद्युतिः पातु मे नासिकाङ्काभ्यो वदनं दैत्यवन्धितः वदनं चोषणः पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु
कुक्षिं पातु मनोभ्रजः नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः जानुं जाढ्यहरः पातु जङ्घे ज्ञानवतां भरः गुल्फौ गुणनिधिः पातु पातु पाधौ भराम्भरः स्वर्णान्यङ्घानि मे पातु स्वर्णमाला परिष्कृतः य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः इति श्रीब्रह्माण्डपुराणे शुक्रकवचं शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे मे चन्दनद्युतिः पातु मे नासिकाङ्काभ्यो वदनं दैत्यवन्धितः वदनं चोषणः पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु कुक्षिं पातु मनोभ्रजः नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः जानुं जाढ्यहरः पातु जङ्घे ज्ञानवतां भरः गुल्फौ गुणनिधिः पातु पातु पाधौ भराम्भरः स्वर्णान्यङ्घानि मे पातु स्वर्णमाला परिष्कृतः य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः इति श्रीब्रह्माण्डपुराणे शुक्रकवचं शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे मे चन्दनद्युतिः पातु मे नासिकाङ्काभ्यो वदनं दैत्यवन्धितः वदनं चोषणः पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु कुक्षिं पातु मनोभ्रजः नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः जानुं जाढ्यहरः पातु जङ्घे ज्ञानवतां भरः गुल्फौ गुणनिधिः पातु पातु पाधौ भराम्भरः स्वर्णान्यङ्घानि मे पातु स्वर्णमाला परिष्कृतः य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः इति श्रीब्रह्माण्डपुराणे शुक्रकवचं